श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् चतुर्थः सर्गः दुःस्वप्रदर्शनादभिषेक भयमाशङ्कमानो दशरथस्तदैव राममानाय भरतागमनात् प्रागेवाभिषेकः सम्पाद्य इति निवेद्य सीतया सममाचरितव्यां व्रतचर्यामादिदेश दशरथाभ्यनुज्ञातो रामः कौसल्यान्तःपुरं प्रविश्य तयाशीर्भिरभिवर्धितः सन् पूर्वं तत्रागतया सीतया समं स्ववासं प्राप गतेष्वतनृपो भूयः पौरेषु सह मन्त्रिभिः मन्त्रयित्वा ततश्चक्रे निश्चयज्ञस्य निश्चयम् श्वयेव पुष्यो भविता शोभिषेष्ठ्यस्तु मे सुतः रामो राजीवपत्राक्षो युवराज इति प्रभुः अतान्तर्गृहमाविश्य राजा दशरथस्तदा सूतमामन्त्रयामास रामं पुनरिहानय प्रतिगृह्यतु तद्वाक्यं सूतः पुनरुपाययो रामस्य भवनं शीघ्रं राममानायितुं पुनः द्वास्थैराविदे आवोदितं तस्य द्वास्थैरावोदितं तस्य रामायागमनं पुनः श्रुत्वैव चापि रामस्तं प्राप्तं शङ्कान्वितो भवत् प्रवेश्य चैनं त्वरितो रामो वचनमब्रवीत् यदा गमनकृत्यन्ते भूयस्तद्भूह्य शेषतः तमुवाच ततसूतो राजा त्वां द्रष्टुमिच्छति श्रुत्वा प्रमाणं तत्र त्वं गमनायेतराय वा इति सूतवच श्रुत्वा रामोऽपि त्वरयान्वितः प्रययौ राजभवनं पुनर्द्रष्टुं नरेश्वरं तं श्रुत्वा समनुप्राप्तं रामं दशरथो नृपः प्रवेशयामास गृहं विवक्षुः प्रियमुत्तमं प्रविशन्नेव च श्रीमान् राघवो भवनं पितुः ददर्श पितरं द्वारात् प्रणिपत्य कृताञ्जलिः प्रणमन्तं तमुत्थाप्य सम्परिष्वज्य भूमिपः प्रदिश्य चासनं चास्मै रामं च पुनरब्रवीत् रामवृद्धोऽस्मि दीर्घायुष्भुक्ता भोगाय तेष्सिताः यतेप्सिताः अन्नवद्भिकृतशतैर्यथेष्टं भूरि दक्षिणैः जातमिष्टमव अपत्यं मे त्वमद्यानुपमं भुवि दत्तमिष्टमधीपं च मया पुरुषसत्तमम् अनुभूतानि चेष्टानि मया वीरसुखान्यपि देवर्षि पितृवा विप्राणाम् अनृणोऽस्मि तथात्मनः न किञ्चिन् मम कर्तव्यं तवान् यत्राभिषेचनात् अतो यत्त्वामहं भूयां तन्मे त्वं कर्तुमर्हसि अद्य प्रकृतयः सर्वांस्त्वामिच्छन्ति नराधिपम् अतस्त्वामिवराजानम् अभिषेक्ष्यामि पुत्रक अपि चाद्य शुभान् राम स्वप्नान् पश्यामि राघव सनिर्घाता दिवोल्काश्च पतन्ति हि महास्वनाः अवष्टब्धं च मे राम नक्षत्रं दारुणग्रहैः आवेदयन्ति दैवज्ञा सूयोऽङ्गारकराहुभिः प्रायेण च निमित्तानामीदृशानां समुद्भवे राजा हि मृत्युमाप्नोति घोरां चापदमृच्छति तद्यावदेव मे चेतो न विमुह्यति राघव तावदेवाभिषिञ्चस्व चला हि प्राणिनां मतिः अद्य चन्द्रोऽभ्युपगमत् पुष्यात् पूर्वं पुनर्वसुं श्वः पुष्य योगं नियतं वक्ष्यन्ते दैवचिन्तकाः
तत्र पुष्येऽभिषिञ्चस्व मनस्त्वरयतीव माम् श्वस्त्वाहमभिषेक्ष्यामि यौवराजे परन्तप तस्मात् त्वयाद्य प्रभृति निषेयं नियतात्मना सहवध्वोपवस्तव्या दर्भप्रस्तरशायिना सुहृदश प्रमत्तास्त्वां रक्षन्त्वद्य सम्मततः भवन्ति बहुविघ्नानि कार्याण्येवं विधानि विप्रोषितश्च भरतो यावदेव पुराधितः तावदेवाभिषेकस्ते प्राप्तकालो मतो मम कामं खलु सतां वृत्ते भ्राता ते भरतस्थितः ज्येष्ठानुवर्ती धर्मात्मा सानुक्रोशो जितेन्द्रियः किं नु चित्तं मनुष्याणामनि अनित्यमिति मे मतं सतां च धर्मनित्यानां कृतशोभिच राघव इत्युक्तसोऽभ्यनुज्ञातश्वो भविष्यभिषेचने व्रजेति रामपितरम् अभिभाष्याभ्य याद् गृहम् प्रविश्य चात्मनो द्वेष्म राज्ञादिष्टोऽभिषेचने तत्क्षणादेव निष्क्रम्य मातुरन्तःपुरं ययौ तत्र तां प्रवणामेव मातरं क्षौमवासिनीं वाग्यतां देवतागारे ददर्शायाचतीं श्रियम् प्रागेव चागता तत्र सुमित्रा लक्ष्मणस्तथा सीता च नायिता श्रुत्वा प्रियं रामाभिषेचनं तस्मिन् कालेऽपि कौसल्या तस्तावामी लेक्षणां सुमित्रयान्वास्त्यमाना सीतया लक्ष्मणेन च श्रुत्वा पुष्येच्छ पुत्रस्य यौवराज्येऽपि शेचनं प्राणायामेन पुरुषं ध्यायमान जनार्दनं तथा स नियमामेव सोऽभिगम्याभिवाद्य च उवाच वचनं रामो हर्षयन्स्तामिदं वरम् अम्ब पित्रा नियुक्तोऽस्मि प्रजापालनकर्मणि भविताश्वोऽभिषेको मे यथा मे शासनं पितुः सीतयाप्युपवस्थव्या व्रजनीयं मया सह एवमुक्तम् उपाध्यायै सहि मा मुक्तवान् पिता यानि यत्र योग्यानि शोभाविन्यभिषेचने तानि मे मङ्गलान्यद्य वैदेह्यश्चैव कारय एतत् श्रुत्वा तु कौसल्या चिरकालाभिकाङ्क्षितं हर्षबाष्पाकुलं वाक्यम् इदं राममभाषत वत्स राम चिरं जीव हतास्ते परिपन्तिनः ज्ञातीन्मे त्वं श्रियायुक्त सुमित्रायाश्च नन्दय कल्याणे भतनक्षत्रे मया जातोऽसि पुत्रक येन त्वया दशरथो गुणैराराधितः पिता अमोघं वत मे क्षान्तं पुरुषे पुष्करे क्षणे येयमिक्ष्वाकुराज्यश्रीः पुत्र त्वां संश्रयिष्यति इत्येवमुक्तो मात्रा तु रामो भ्रातरमब्रवीत् प्राञ्जलिं प्रह्वमासीनम् अभिवीक्ष्य स्मयन्निव लक्ष्मणे मां मया सार्घं प्रसाधित्वं वसुन्धरां द्वितीयं मेऽन्तरात्मानं त्वामियं श्रीरूपस्थिता सौमित्रे भुङ्क्ष्व भोगांस्त्वं इष्टान् राज्यफलानि च जीवितं चापि राज्यं च त्वदर्थमभिकामये इत्युक्त्वा लक्ष्मणं रामो मातरा अभिवाद्य च
अभ्यनुज्ञाप्य सीतां च ययौ स्वं च निवेशनम्। इत्याशे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे चतुर्थः सर्गः।